शमग्निरग्निभिस्करच्छन्नस्तपद सूर्यः संवातो वा परपा अपश्रितः। ॐ उद्बुध्यस्वाग्ने पृथिया कृत्येन विष्टापूर्ते सुपुंसुदेथा वयम् च पुनः कुण्वग्निस्त्वा पितरम् जुवानमन्वाताकुं सयत्तयतन्तु मेतम् इदम् विष्णुर्विचक्रमे त्रेधानितिथे पदम् समोढस्य भागं सुरे सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिम् विश्वतो वृत्तात्यतिष्ठद्दशाङ्गुलम्। ॐ इदकुं सत्तेभ्यो हविरस्तुरुष्टम् आश्रेषा जेषामनयन्ति चेतः ये अन्तरिक्षम् पृथिवीं क्षयन्ति तेन सत्त्वासोऽहमागमिष्ठाः ये रोचने सूर्यस्यापि सत्त्वाः ये दिवम् देवीमनुसञ्चरन्ति येषा वा श्रेषा अनयन्ति कामम् तेभ्यः सर्पेभ्यो मध्यमज्जुहोमि। ॐ इन्द्रो ज्येष्ठामनुनक्षत्रमेति यस्मिन् वृत्रम् वृत्रतूर्ये ददार तस्मिन् भजमृदन्तहानाः क्षुधन्तरे मधुरतिन्दुरिष्टिम् पुरन्दराय वृषभाय दुष्टरे षाढाय सहमानाय मेघुषे इन्द्राय ज्येष्ठामधुबद्ध्वाना गुरुम् कृणोतु यजमानाय लोकम्। ॐ पूषा रेवत्यन्वेति पन्थाम् पुष्टिपदे पशुकावाजवस्त्यौ इमानि हव्या प्रियदादुषाणा सुखैर्नो जानैरुपजातान् यज्ञम् क्षुद्रान् पशून् रक्षतु दैवतीनः गावो नो अश्वाकम् अन्वेतु पूषा अन्नकं रक्षन्तो बहुधा विरूपम् वाजकं सनुतान्यजमानाय यज्ञम्। ॐ यथास्थानं गर्भिण्यः योऽसोदपन्विदेति सर्वेषां भूतानां प्राणानादायोदेति मामे प्रजायामा पशूनां मां प्राणानादायोदकाः असंयोस्तमेति सर्वेषां भूतानां प्राणानादायास्तमेति मामे प्रजायामा पशूनां मां प्राणानादायास्तङ्गाः असौय आपूर्यति सर्वेषां भूतानां प्राणैरापूर्यति मामे प्रजायामा पशूनां मां प्राणैरापूरिष्ठाः असूया पक्षीयति सर्वेषां भूतानां प्राणैरपक्षीयति मामे प्रजायामा पशूनां मां प्राणैरपक्षेष्ठाः अमोनि नक्षत्राणि सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामा पशूनां मां प्राणैरपप्रसर्पतमोत्सृपद इमे मासाश्चार्थमासाश्च सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामा पशूनां मां मम प्राणैरपप्रसर्पतमोत्सृपद इमा ऋतवः सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामा पशूनां मां मम प्राणेन प्रसर्पतमोत्सृपद अयं संवत्सरः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामा पशूनां मां मम प्राणैरपप्रसर्पमोत्सृप इदमहः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामा पशूनां मां मम प्राणैरपप्रसर्पमोत्सृप इयगुं रात्रिः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामा पशूनां मां मम प्राणैरपप्रसर्पमोत्सृप। ॐ भूर्भुवस्वः एतद्वो मिथुनं मानो मिथुनकं रेध्वम्। ॐ माशतो मृत्यो मापधीर्मा मे बलं विगृहो मा प्रमोषीः प्रजां मामे रीरिष आयुरग्नरक्षसं वा विषाविधेम। ॐ दिशा मे श्रोत्रे श्रिताः श्रोत्रगुं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि। महाकाली महालक्ष्मी महासरस्वती स्वरूप श्री पराम्बिकादेव्यै नमः। कर्पूरनीराजनं दर्शयामि। नीराजनानन्तरं पुष्पार्घ्यं समर्पयामि। हर नमः पार्वतीपतये हर हर महादेव। ॐ शमद्यरग्निभिस्करच्छन्नस्तपद सूर्यः संवातो वात्परपापश्रितः। ॐ बृहस्पते अतिगतर्यो अर्हाद्युमद्विभाति कृतमज्जनेषु यद्देदयच्छवसर्तप्रजातत तस्मासु द्रविणन्धेहि चित्रम् ब्रह्मजज्ञानं प्रथमं पुरस्तात् विसीमतः सुरुचोभेन आवह समृद्धया उपमानस्य विष्ठाः सतश्चयो निवसतश्च पिबः इन्द्रं वा विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः। ॐ पुनर्नो देव्यतिथि स्पृणातु पुनर्वसो नः पुनरेताः यज्ञम् पुनर्नो देवा अभियन्तु सर्वे पुनः पुनर्वा हविषा जनामः देवान देव्यतिथिरनर्वा विश्वस्य भद्रे जगतः प्रतिष्ठा पुनर्वसो हविषा वृद्धयन्ति प्रियं देवानामुप्येतु गाथः। ॐ उपहूताः पितरो ये मुखासु अनाजवसः सुकृतः सुकृत्याः तेन नक्षत्रे हवमागमिष्ठाः सुधाभिर्यज्ञं प्रगतं जुषन्ताम् ये अग्निदग्धाः येनग्निदग्धाः ये मम लोकं पितराः क्षयन्ति यागश्च विद्मयागं वचनप्रविद्मा मखास यज्ञगो सुकृतं जुषन्ताम्। ॐ अज एकपादुदगात् पुरस्तात् विश्वाभूतानि प्रतिमोतमानानि। यजमानः तस्य देवाः प्रसमञ्जन्ति सर्वे रोष्टपदासो अमृतस्य गोपाः युद्धाजमानस्य विधान उग्रः आन्तरिक्षवरहतगन्ध्यान् तकं सूर्यं देवभजमेकपादं रोष्टपदासो अनयन्ति सर्वे। अथादित्यस्याष्टपुरुषस्य वसूनामादित्यानागस्थाने स्तुतेजसा पानि रुद्राणामादित्यानागस्थाने स्तुतेजसा पानि आदित्यानामादित्यानागस्थाने स्तुतेजसा पानि सताकं सत्यानाम् आदित्यानागस्थाने स्तुतेजसा पानि अभिधून्वतामभिघ्नताम् पार्वताम् मृताम् आदित्यानागस्थाने स्तुतेजसा पानि ऋभूणामादित्यानागस्थाने स्तुतेजसा पानि विश्वेषां देवानाम् आदित्यानागस्थाने स्तुतेजसा पानि संवत्सरस्य सवितुः आदित्यस्य स्थाने स्तुतेजसा पानि ॐ भूर्भुवस्वः रश्मयो वो मिथुर्मानो मिथुरोगम् व्रीढ्वम् ॐ मानो महान्तमतमानो अर्भकम् मान उक्षन्तमतमान उक्षितम् मानवति पितरम्बोधमातरम् प्रिया मानस्तनुवोर्द्ररीरिषः मानस्त्वकेतन मान आयुषिमानो गोषुमानो अस्ते शरीरिषः वीरान् मानोर्द्रभावितोपधीर विष्मन्तो नमसा विधेमते। ॐ आपो मेरे हृदये हृदयं वै अहमृते अमृतं ब्रह्मणि। महाकाली महालक्ष्मी महासरस्वती स्वरूप श्री चण्डी पराम्बिका देव्यै नमः। कर्पूर नीराजनं दर्शयामि। नीराजनानन्तरं श्रद्धाचमनीयं समर्पयामि। नमस्करामि। नमस्कारान् समर्पयामि। हर नमः पार्वतीपतये हर हर महादेव। ॐ शमद्युरग्निभिस्करच्छन्नस्तपतु सूर्यः शम्भातो वात्मरपापश्रिता। ॐ शुक्रन्ते अन्यद्यरतन्ते अन्यद्विषुरूपे अनेद्यमनिवासि विश्वानि माजा वसुस्पृधावो भद्राते पूषन्नेरातिरस्तु इन्द्राणी भासुनारिषु सुपत्नी भामश्रवम् अन्यस्यापरञ्चरजरसामदेवतिः इन्द्रत्वाहिबाहित्वमञ्जिताशास्याते अभिवस्तुतस्य तव प्रणीते तव शूरशर्मन्नाभिवासन्ति कवयस्सु यज्ञाः। ॐ अपपात्मानं प्रणेर्भरन्तु तथ्यवो राजा भगवान् विदष्टाम् लोकस्य राजा महतो महानिः सुगन्धपन्थामगलिं कृणोतु। यस्मिन् नक्षत्रे जपयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रकम् अभिषाजनाम तव प्रात्मानं प्रणेर्भरन्तु। ॐ कपार्पतिः फल्गुनी नाम सित्त्वम् तदर्यमनुकरुणमित्रचारु तन्पादयकं सरितारकं श्रीणाम् जीवा जीवन्तमं सन्तिषेम ये देवा विश्वा भुवनानि सिञ्चिता यस्य देवा अनुसिञ्चन्ति चेतः अर्यमा राजाजनस्तु विष्मान् फल्गुनी नाम शुभोरोरवीति। ॐ या दिव्या आपः सम्भवो या अन्तरिक्षमुदपार्थिवेद्याः यासापषाढा अनुयन्तिकम् तान् आवश्यग्स्यो नाभवन्तु याश्च गोप्या याश्च नाद्याः समुद्रिकाः याश्च वैशन्तीयतुप्रासुचीर्याः यासामषाढा मधुभक्षयन्ति तान् आवश्यग्स्यो नाभवन्तु। ॐ आरोगस्य स्थाने स्तुतेजसा भानि राजस्य स्थाने स्तुतेजसा भानि पटलस्य स्थाने स्तुतेजसा भानि पतङ्गस्य स्थाने स्तुतेजसा भानि स्वर्णरस्य स्थाने स्तुतेजसा भानि ज्योतिषीमतस्य स्थाने स्तुतेजसा भानि विभासस्य स्थाने स्तुतेजसा भानि कश्यपस्य स्थाने स्तुतेजसा भानि। ॐ भूर्भुवस्वः आपो वो मिथुनं मानो मिथुनकुं व्रीढ्वम्। ॐ प्रजापतेरपदेतान्यन्यो विश्वाजातानि परिता बभूव यत्कामास्ते जुहवस्तन्नोऽस्तु भजग्स्यां मृतयोरयीणाम् स्वस्तिता विशस्पतिर्वृत्रः विमृधो वशी वीरेन्द्र प्रभेतुनः स्वस्तिता अभयङ्करः। ॐ पृथिवी मे शरीरे स्थिता शरीरं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि। महाकाली महालक्ष्मी महासरस्वती स्वरूप श्री पराम्बिका देव्यै नमः। कर्पूर नीराजनं दर्शयामि। नीराजनानन्तरं पुष्पार्घ्यं समर्पयामि। नमस्करामि। नमस्कारान् समर्पयामि। हर नमः पार्वतीपतये हर हर महादेव। हर ॐ शमद्भिरग्निभिस्करच्छन्नस्तपति सूर्यः शम्भातो वात्मरपा अपश्रितः। ॐ शमद्भिरग्निभिस्करच्छन्नस्तपति सूर्यः शम्भातो वात्मरपा अपश्रितः यमाय सोमकं हृदयमाय जुगताभिः यमकं हयज्ञो गच्छत्यग्निदूतो अलङ्कृतः प्रजापतेन प्रदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहवस्तन्नोऽस्त्रजग्स्यामपतयोरयेणाम् ॐ बृहस्पतिः प्रथमं जायमानः तिष्यन् नक्षत्रमभिसम्बभूव श्रेष्ठो देवानां पृतनासु विष्णुः दिशो न सर्वा अभयन्नास्तु दिश्यः पुरस्तादुतमध्यतो नः बृहस्पतिर्न परिपाद पश्चात् बाधेतान् द्वेषो अभयं कृताम् सुवीर्यस्य पतयस्याम। ॐ मृत्यास्महव्यैर्नमसोपसद्य मित्रदेवं मित्रधेयन्नास्तु अनुराधानभिक्षावृद्धयन्तः शतञ्जीवेव जगतः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधा सहिते वदन्ति तन्मित्र एति पृथिवीर्देवजानीः हिरण्यये पृततेरन्तरिक्षे। ॐ बहिर्पुत्रियः प्रथमान एति श्रेष्ठो देवानामतमानः। मानुषाणाम् तं ब्राह्मणाः सोमपाः सोम्यासः रोष्टपदासो अभिरक्षन्ति सर्वे चत्वार एकमपि देवाः रोष्टपदास इति ते पुत्रियं वर्षत्यग्रस्तुवन्तः हरिगो रक्षन्ति नमसो वसद्या। ॐ एकादशगुरुणस्येकादशस्येकस्य प्रभ्राजमानानागमुद्राणागस्थाने स्तुतेजसा यवदातानागमुद्राणागस्थाने स्तुतेजसा वासुकविद्युतानागमुद्राणागस्थाने स्तुतेजसा रजतानागमुद्राणागस्थाने स्तुतेजसा परुषाणागमुद्राणागस्थाने स्तुतेजसा श्यामानागमुद्राणागस्थाने स्तुतेजसा कपिलानागमुद्राणागस्थाने स्तुतेजसा अतिरोहितानागमुद्राणागस्थाने स्तुतेजसा ऊर्ध्वानागमुद्राणागस्थाने अपपदन्तानागमुद्राणागस्थाने वैद्युतानागमुद्राणागस्थाने स्तुतेजसा बभ्राजमानीनागमुद्राणीनागस्थाने स्तुतेजसा यमदातीनागमुद्राणीनागस्थाने स्तुतेजसा वासुकवैद्युतेनागमुद्राणीनागस्थाने स्तुतेजसा रजतानागमुद्राणीनागस्थाने स्तुतेजसा परुषाणागमुद्राणीनागस्थाने स्तुतेजसा श्यामानागमुद्राणीनागस्थाने स्तुतेजसा कपिलानागमुद्राणीनागस्थाने स्तुतेजसा अतिरोहितीनागमुद्राणीनागस्थाने स्तुतेजसा ऊर्ध्वानागमुद्राणीनागस्थाने स्तुतेजसा अपपदन्तीनागमुद्राणीनागस्थाने स्तुतेजसा वैद्युतीनागमुद्राणीनागस्थाने स्तुतेजसा ॐ भूर्भुवस्वः रूपाणि वो मिथुनं मानो मिथुनकं व्रीढ्वम् त्र्यम्बकं जयामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकं बन्धनान् मृत्योर्मुक्षीजमामृतात् एते सहस्रमेतं भाषा मृत्योर्मृत्याजान्तमे तान् यज्ञस्य वायजा सत्त्वा नवयजामहे। कामोकार्षीन्नमो नमः कामोकार्षीत् कामकरोजनाहं करोमि कामकृत्तानाहं कृत्ता कामकारयिता अहङ्कारयिता एष ते कामकामाय स्वाहा। ओषधि वनस्पतयो वेदोमदस्थिता लोमानि हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि। श्री पराम्बिकादेव्यै नमः। कर्पूर नीराजनं दर्शयामि। नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि। नमस्करोमि। हर नमः पार्वतीपतये हर हर महादेव। ॐ सूर्यः शम्बातो वात्तरपा अपश्रितः। ॐ कयानश्चित्र आभुवदूती सदा पृथः सखा कया श्रिष्ठया वृता आलिङ्गौ पृष्ठनिक्रमे दशनं मातरं पुनः पितरं च प्रियं स्वः। नमोऽस्तु सर्पेभ्यो ये केन पृथिवीमनो ये अन्तरिक्षे ये द्वितेभ्यः सर्पेभ्यो नमः। ॐ आर्द्रगा रुद्रप्रथमानयति श्रेष्ठो देवानां पतिरिध्रियाणां नक्षत्रमस्य हविषा विधेम मारुप्रजाकुमरीर्षण्मोतवीरान् एते रुद्रस्य परिणो वृणक्तु आर्द्रा नक्षत्रं निषदागुं हविर्दः मुञ्चमानो दुरितानि विश्वाः अपाघशकुसन्नतापरातिम्। ॐ वायुर्नक्षत्रमध्ये धनिष्ठाः दिग्मशृङ्गो वृषभोरोरमाणः समेयं भुवनामाधरिष्ठाः अबद्धेशागुं सुरतापरातिः। तन्नो वायुस्तु धनिष्ठ्या शृणोतु तन्नक्षत्रं भूरिदास्तु नित्यम् तन्नो देवासो हरियानन्तु कामम् यथा तदेव दुरितानि विश्वाः। ॐ क्षत्रस्य राजा वरुणोऽधि राजः नक्षत्राणागं शतभिषग्वसिष्ठः तव देवेभ्यः कृणुतो दीर्घमायुः शतकं सहस्राभेषदानि दत्तः यज्ञं नो राजा वरुण उपयातु तन्नो विश्वे अभिसञ्जन्तु देवाः तन्नो नक्षत्रकं शतभिषग्विषाणं दीर्घमायुः प्रतिरद्भेषजानि। ॐ समग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्परपा अपसृतः। ॐ केतुं कृण्वन्न केतवे पेशोमर्या अपेशसे समषद्भिरजानसाः सचित्रचित्रं चदयन्तमस्मे चित्रक्षत्रचित्रतमं प्रयोधाम् चन्द्रं निजिं पुरवीरं बृहन्तं चन्द्रसन्धाभिर्कृणतेजुवस्व ब्रह्मा देवानां पदवीकवीनां ऋषिविप्राणां महेशोप्रियाणां शेनो गृध्राणागस्वरिपराणां सोमः पवित्रपत्केतरे बन्धो। ॐ तदश्विनामश्वजुरोपयातां शुभं गविष्ठो सुयमेभिरश्वैः स्वं नक्षत्रकं हविषा निरन्तौ मध्वा सम्पृक्तो यजुषा समुक्तौ यो देवानां विरोहव्यबाहौ विश्वस्य दूतामृतस्य गोपौ तव नक्षत्रं जुषाणोपजातां नमोऽश्विभ्यां कृणमोऽश्वयुभ्याम्। ॐ उपहूताः पितरोजे मुखासु मनोनिवसस्तु कृतस्य कृत्याः तेन नक्षत्रे हवमागविष्ठाः सुधाभिर्यज्ञं प्रगतं जुषन्ताम् ये अग्निदग्धा ये नग्निदग्धाः ये मुल्लोकं पितरः क्षयन्ति यागश्च पद्मयागं मुखासु यज्ञं सुकृतं जुषन्ताम्। ॐ मूलं प्रजां वीरपते विधेय पराच्येतनिर्पुरा च गोभिर्नक्षत्रं पशुभिः समक्तम् आर्भोजाद्यरमानाय मत्यम् आर्नो अद्यसुपिते दधातु मूलं नक्षत्रमिति यद्वदन्ति पराचीं वाचा निरुदामि शिवं प्रजायै शिवमस्तु मह्यम्। ॐ। नम हिरण्याय च प्रपथ्याय च नमः किगुंशराय च क्षेणाय च नमः कवर्तने च पुनस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तव्याय च गेह्याय च नमः काव्याय च परेष्ठाय च नमो हृदयाय च नवेष्याय च नमः पाकसन्ध्याय च नमस्त्याय च नमः शुष्याय च हरित्याय च नमो रोप्याय च वर्प्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्ण्याय च पर्णसिद्ध्याय च नमो नमो गुणमाणाय च विघ्रते च नम आख्यते च प्रख्यते च नमो भक्तिरिकेभ्यो देवानागमहृदयेभ्यो नमो क्षीणकेभ्यो नमावचन्वकेभ्यो नम नमः आनिरहतेभ्यो नम आमीवद्गेभ्यः ॐ एकश्च मे बृहिश्च मे वेदिश्च मे तिष्ठिकाश्च मे स्मृतिश्च मे प्रजाश्च मे ग्रावाणश्च मे स्वरवश्च मे उपर्णाश्च मे श्रवणे च मे द्रोणकलश्च मे पादित्यानि च मे बोधभृच्च मे आधमनीयश्च मे आग्नेयेभ्यश्च मे वृद्धाश्च मे गृहाश्च मे सुतश्च मे पुरोणाशाश्च मे पथताश्च मे वृद्धश्च मे स्वकाकारश्च मे ॐ शान्तिः शान्तिः शान्तिः। ॐ इन्द्रो मे बले श्रितः बलगो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि मूर्धा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ईशानो मे मञ्जौ श्रितः मञ्जुर्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आत्मा आत्मनि स्थितः आत्मा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पुनः आत्मा पुनरागात् पुनः प्राणः पुनराकोतमागात् वैश्वानरो अन्तस्तिष्ठत्वमृतस्य गोपा। महाकाली महालक्ष्मी महात्रस्वती स्वरूप श्री पराम्बिकादेव्यै नमः। कर्पूर नीराजनं दर्शयामि। नीराजनानन्तरं सिद्धाचमनं समर्पयामि। नमस्करोमि नमस्कारान् समर्पयामि। हर नमः पार्वतीपतये हर हर महादेव। हर मन्त्रपुष्पम् ॐ लक्ष्मीं समुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेव वनितां लोकैकदीपाङ्कुरा श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्र गङ्गाधरा तां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्नामप सर्वदा कुशोपाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीन्दां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलेनस्य यः परः स महेश्वरः। महाकाली महालक्ष्मी महासरस्वती स्वरूप श्री पराम्बिका देव्यै नमः। पादारविन्दयोः विधूक्त सुवर्णदिव्य मन्त्रपुष्पाञ्जलिं समर्पयामि। नमस्करोमि नमस्कारान् समर्पयामि। भावनया हस्तपूर्वक नमस्कारान् समर्पयामि। साष्टाङ्ग नमस्कारं समर्पयामि। ॐ चित्रं समर्पयामि। चामराभ्यां यामि नृत्यं नृत्यामि गीतं श्रावयामि अश्वानारोहयामि समस्तान्दोलिकादिशक्त्योपचार भक्तोपचार मन्त्रोपचार वेदोपचार सर्वोपचार पूजा समर्पयामि। अपराधसहस्राणि कृजन्ते हरिजं मया दासो जपतिमां क्षमस्व परमेश्वर। अपराध नमस्कारान् समर्पयामि। अनेन अन्योन्य ब्राह्मण सहायेन सर्वेषां यजमानानां सङ्कल्पित महादेव पूजनेन भगवती सर्वात्मिका फलं श्री महाकाली महालक्ष्मी महासरस्वती स्वरूप श्री पराम्बिका देव्यर्पितमस्तु। एतत् फलं श्रेष्ठग्रहदेवतार्पणमस्तु। ॐ नम आव्याधिनीभ्यः आं व्याधिनेभ्यो विविध्यन्तेभ्यः व्याधिनीभ्य इत्याव्याधिनीभ्यः विविध्यन्तेभ्यश्च विद्यन्तेभ्य इति विद्यन्तेभ्यः नमो नमः। नमो नमः। उगणाभ्यः गणाभ्यस्त्रिगुं हतेभ्यः हतेभ्यश्च नमो नमः। नमो नमः। नमो कृत्सेभ्यः कृत्सेभ्यो कृत्सपदिभ्यः सपदिभ्यश्च कृत्सपदिभ्यजिति कृत्सपदिभ्यः नमो नमः। नमो नमः। नमो भ्रातेभ्यः भ्रातेभ्यो भ्रातपतिभ्यः भ्रातपतिभ्यश्च भ्रातपतिभ्य इति भ्रातपतिभ्यः नमो नमः। नमो नमः। नमो गणेभ्यः गणेभ्यो गणपतिभ्यः गणपतिभ्यश्च गणपतिभ्यजिति गणपतिभ्यः नमो नमः। नमो नमः। नमो विरूपेभ्यः विरूपेभ्यो विश्वरूपेभ्यः। विश्वरूपेभ्यजिति वीरूपेभ्यः विश्वरूपेभ्यश्च विश्वरूपेभ्यजिति विश्वारूपेभ्यः ओ नमः नमो नमः नमो महद्भ्यः महद्भ्यः क्षुल्लकेभ्यः भ्यजति महतोभ्यः क्षुल्लकेभ्यश्च नमो नमः नमो नमः नमो रथिभ्यः रथिभ्यो रथेभ्यः रथिभ्य इति रथिभ्यः रथेभ्यश्च ओ नमः नमो नमः नमो रथेभ्यः रथेभ्यो रथपतिभ्यः रथपतिभ्यश्च रथपतिभ्य इति रथपतिभ्यः नमो नमः नमो नमः नमः सेनाभ्यः सेनाभ्यः सेनानिभ्यः सेनानिभ्यश्च सेनानिभ्यजति सेनानेभ्यः ओ नमः नमो नमः नमः क्षत्रुभ्यः क्षत्रुभ्यः सङ्ग्रहीतृभ्यः क्षत्रुभ्यजति क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च सङ्ग्रहेतृभ्यजति सङ्ग्रहेतृभ्यः ओ नमः नमो नमः नमस्तक्षभ्यः तक्षभ्यो रथकारेभ्यः तक्षभ्यजति दक्षाभ्यः रथकारेभ्यश्च रथकारेभ्यजति रथाकारेभ्यः ओ नमः नमो नमः नमः कुलालेभ्यः कुलालेभ्यः कर्मारेभ्यः कर्मारेभ्यश्च ओ नमः नमो नमः नमः पुञ्जिष्ठेभ्यः निर्दिष्टेभ्यो निषादेभ्यः साधेभ्यश्च ओ नमः नमो नमः नम ईशकृद्भ्यः सुकृद्भ्यो धन्वकृद्भ्यः शकृभ्यजति शकृतोभ्यः धन्वकृद्भ्यश्च वकृभ्यजति धन्वकृतोभ्यः ओ नमः नमो नमः नमो मृगजुभ्यः मृगजुभ्यः स्वनिभ्यः भजति मृगजोभ्यः स्वनिभ्यश्च स्वनिभ्यजति स्वनेभ्यः ओ नमः नमो नमः नमः स्वभ्यः स्वभ्यः स्वपतिभ्यः स्वभ्यजति स्वाभ्यः स्वपतिभ्यश्च स्वपतिभ्यजति स्वपतिभ्यः ओ नमः नम इति नमः नमो भवाय भवाय च रुद्राय रुद्राय च च नमः नमः शर्वाय शर्वाय च पशुपतये पशुपतये च पशुपतय इति पशुपतये च नमः नमो नीलग्रीवाय नीलग्रीवाय च नीलग्रीवायेति नीलाग्रीवाय श्रीकण्ठाय श्रीकण्ठाय च श्रीकण्ठायेति श्रीकण्ठाय च नमः नमः कवर्दिने कवर्दिने च संयुक्तकेशाय युक्तकेशाय च युक्तकेशायेति युक्ताकेशाय च नमः नमः सहस्राक्षाय सहस्राक्षाय च सहस्राक्षायेति सहस्राक्षाय च शतधन्वने शतधन्वने च शतधन्वन इति शतधन्वने च नमः नमो गिरिशाय गिरिशाय च शिपिविष्टाय शिपिविष्टाय च शिपिविष्टायेति शिपिविष्टाय च नमः नमो मीढुष्टमाय मीढुष्टमाय च मीढुष्टमायेति मीढुः तमाय चेषुमते शिशुमते च ईशुमतयते च नमः नमो हरस्वाय हरस्वाय च वामनाय वामनाय च नमः नमो बृहते बृहते च ऋषीयसे ऋषीयसे च नमः नमो वृद्धाय वृद्धाय च संवृध्वने संवृध्वने च संवृध्वनजिति संवृध्वने च नमः नमो अग्र्याय अग्र्याय च प्रथमाय प्रथमाय च नमः नम आशवे आशवे च साजिराय शिराय च नमः नमः शीघ्रियाय शीघ्रियाय च शीघ्राय शीघ्राय च नमः नम ऊर्व्याय ऊर्म्याय च चावस्वन्याय स्वन्याय च अवस्वन्यायेत्यवस्वन्याय नमः नमः स्रोतस्याय स्रोतस्याय च च दीप्याय दीप्याय च चेति च ॐ घृतवन्तं कुलाजनं कुलाजनं घृतवन्तं घृतवन्तं कुलाजनको राजो राजः कुलाजनं घृतवन्तं घृतवन्तं कुलाजनको राजा कुलाजनकुं राजो राजः कुल घृतवन्तमिति घृतवन्तम् कुलाजनको राजो राजः कुलाजनं कुलाजनको राजस्फोटं पोषको राजः कुलाजनं कुलाजनको राजस्फोटम् राजस्पोषं पोषकुं राजो राजस्पोषकुं सहस्रिणकुं सहस्रिणं पोषकुं राजो राजस्पोषकुं सहस्रिणम् पोषकं सहस्रिणकं सहस्रिणं पोषं पोषकं सहस्रिणं भेदो भेदः सहस्रिणं पोषं पोषकं सहस्रिणं भेदः सहस्रिणं भेदो भेदः सहस्रिणकुं सहस्रिणं भेदो ददातु ददातु भेदः सहस्रिणकुं सहस्रिणं भेदो ददातु भेदो ददातु ददातु भेदो भेदो ददातु भाजिनं भाजिनं ददातु भेदो भेदो ददातु भाजिनम् ददातु भाजनं भाजनं ददातु ददातु भाजनमितीति भाजनं ददातु ददातु भाजनमिति भाजनमितीति भाजनं भाजनमित्याहेति भाजनं भाजनमित्याह इत्याहेतीत्याह प्रप्राहेतीत्याह प्रा प्रप्राह प्रसहस्रकं सहस्रं प्राह प्रसहस्रम् प्रसहस्रकुं सहस्रं प्रप्रसहस्रं पशून् पशून् सहस्रं प्रप्रसहस्रं पशून् सहस्रं पशून् पशून् सहस्रकं सहस्रं पशूनाप्नोत्याप्नोति पशून् सहस्रकं सहस्रं पशूनाप्नोति पशूनाप्नोत्याप्नोति पशून् पशूनाप्नोत्याप्नोति पशून् पशूनाप्नोत्या प्राप्नोत्याप्नोत्य। आप्नोत्याप्नोत्यास्यास्याप्नोत्याप्नोत्यास्या अस्यास्यास्य प्रजायां प्रजायामस्यास्य प्रजायां अस्य प्रजायां प्रजायामस्यास्य प्रजायां भाजी भाजी प्रजायामस्यास्य प्रजायां भाजी प्रजायां वाजी वाजी प्रजायां प्रजायां वाजी जायते जायते वाजी प्रजायां प्रजायां वाजी जायते प्रजायामिति प्रजाया वाजी जायते जायते वाजी वाजी जायते यो यो जायते वाजी वाजी जायते यः जाजते यो यो जाजते जाजते य एवमेवं यो जाजते जाजते य एव य एवमेवं यो य एवं वेद वेदैवं यो य एवं वेद एवं वेद वेदैवमेवं वेद वेदेति वेद ज्ञानं विज्ञानं प्रज्ञानं जानत विजानत सङ्कल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तम् श्रेयोपसीय आयत्सम्भूतं भूतम् चित्रः केतुः प्रभानाभा सम्भा ज्योतिष्मागस्तेजस्वानातभग्रस्तपन्नभितपन्न रोचनो रोचमानः शोभनः शोभमानः कल्याणः शतमानं भवति शतायुः पुरुषस्य सेन्द्रिक आयुष्येवेन्द्रिये प्रतिष्ठति। भ्यो नमः। शस्तमन्त्रार्था सत्या सबलाः सन्तु। तथास्तु। वेदोक्तं परिपूर्णमादश्च वस्तु। तथास्तु। आचन्द्रतारार्कं वंशाभिवृद्धिरस्तु। तथास्तु। अस्य गृहे श्रीमहालक्ष्म्यास्थैर्यसिद्धिरस्तु। तथास्तु। सर्वेषां यजमानानां सर्वेषां भक्तजनानां पितृदोषनिवृत्तेरस्तु। तथास्तु। दुर्दोषपरिहारो अस्तु। तथास्तु। गुरुकटाक्षसिद्धिरस्तु। तथास्तु। महाकाली महालक्ष्मी महासरस्वती स्वरूप श्री पराम्बिका देवी अनुग्रह प्रसाद सिद्धिरस्तु। तथास्तु। सत्याः सन्तु यजमानस्य कामा एत आशिषः ప్రాతరేవాశిషः సంతు. నేటితో 42వ కార్యక్రమం సమాప్తమైంది. తిరిగి రేపు 43వ కార్యక్రమంలో కలుసుకుందాం. అంతవరకు సెలవు. నమస్కారం.